मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्वार्थिकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 15 पाठः गतपाठः प्रवृत्तः। अस्मिन् 15 पाठे तत्र सर्वादौ वयं हीयमानपापयोगाच्च इति तत्र सूत्रं पठितवन्तः। विगते पाठे एव अस्य सूत्रस्य आरम्भः कृतः, परन्तु तत्र गतपाठे तावत् प्रकृतसूत्रस्य प्रयोजनं किम् इति अस्माभिः दृष्टम्। क्षेपस्य अविवक्षायाम् इदं सूत्रम् आरब्धं वर्तते। क्षेपे तु पूर्वेण एव सिद्धः भवति कः? तसि प्रत्ययः। तत्र प्रत्युदाहरणं दृष्टं, नाम कर्तरि यदि तृतीया तर्हि तसि प्रत्ययः तस्मात् तृतीयान्तात् न भवति। देवदत्तेन हीयते इति। ततः सूत्रं पठितं षष्ठ्या व्याश्रये इति। षष्ठ्यन्तात् वा तसिः स्यात् नानापक्षसमाश्रयणे इति तत्र अर्थः दृष्टः। देवाः अर्जुनतः अभवन्, आदित्याः करणतः अभवन् इति अर्जुनतः करणतः इति रूपद्वयं पठितम्। अर्जुनस्य करणस्य पक्षे अभवन् इत्यर्थः इति अर्थः अपि तत्र मूले उक्तः। तदनन्तरं तत्रैव प्रत्युदाहरणं दृष्टं, व्याश्रये इति किं? वृक्षस्य शाखा इति। ततः अग्रे सूत्रं पठितं रोगाच्चापनयने इति। रोगवाचिनः षष्ठ्यन्तात् वा तसिः स्यात् चिकित्सायां, नाम रोगस्य अपाकरणार्थे। तत्र प्रवाहिकातः कुरु इति उदाहरणं दृष्टम्। अस्य अर्थः भवति प्रतिकारम् अस्याः कुरु इति। ततः अपनयनार्थः यदि गम्यमानः नास्ति तर्हि तु अयन्तसि प्रत्ययः न भवति, यथा प्रवाहिकायाः प्रकोपनं करोति इति। प्रकृते अपनयनत्वं गम्यमानं नास्ति इति कृत्वा तसि प्रत्ययोऽपि न भवति। ततः तत्र अग्रे सूत्रम् अस्माभिः पठितं कृभ्वस्तियोगे सम्पद्यकर्तरि च्विः इति। अस्य उदाहरणानि तावत् साध्यमानानि वर्तन्ते। तत्र वार्तिकमपि पठितं, नाम अस्य सूत्रस्य अर्थं पूरयति यद्वार्तिकम्। अभूत तद्भाव इति वक्तव्यं, नाम अभूत तद्भावे एव अयं च्विप्रत्ययो भवति। ततः सूत्रार्थः तत्र दृष्टः विकारात्मतां प्राप्नुवत्यां प्रकृतौ वर्तमानात्, नाम विकारात्मकतां
विकारात्मतां प्राप्नोत्यां प्रकृतौ वर्तमानात् विकारशब्दात् स्वार्थे द्विर्वा स्यात् करोत्यादिभिर्योगे नाम गृभु अस् एतद्धातुत्रयस्य योगे सति ततः कृष्णीकरोति इत्यादिषु कृष्ण इत्यत्र अकारात् परतः विद्यमानस्य ईदादेशविधायकं सूत्रम् अपि अस्माभिः पठितम् अस्य च्वौ इति अवर्णस्य ईत् स्यात् च्वौ इति सूत्रार्थः पठितः। पुनः वेरपृक्तस्य नाम च्वि इत्यत्र चकारस्य इति संज्ञा भवति, इकारस्तु उच्चारणार्थकः भवति। अतः तस्य तत्र व इति अवशिष्टः भवति, तस्यापि वेरपृक्तस्य इत्यनेन लोपः भवति। तत्र किञ्च मूले उक्तं च्यन्तत्वात् अव्ययत्वं, नाम च्युत् प्रत्ययान्तत्वम् अस्य वर्तते, अतः अव्ययत्वम् अस्य भवति इति। तत्र कृष्णीकरोति इति उदाहरणम् अस्माभिः दृष्टम्। अकृष्णः कृष्णः सम्पद्यते, तं करोति कृष्णीकरोति इति। कृष्ण इत्यस्मात् च्युत् प्रत्ययः प्रथमान्तात् सुब्लुक् च्वेः सर्वलोपः अस्य च्वौ इत्यनेन तत्र कृष्ण इत्यत्र नकारोत्तरवर्तिनः अकारस्य ईत्वं विधीयते। कृष्णी करोति इति धातोः तु तत्र प्रयोगः भवत्येव, तेन योगः तु कृत एव भवति, अतः कृष्णी करोति इति सिद्ध्यति। इति एतावान् विषयः अस्माभिः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। कृञ्योगे उदाहरति कृष्ण इति वस्तुतः अकृष्णः सन् वेषादिना कृष्णभावं प्राप्नोति इत्यर्थः। तं करोति इति अकृष्णं कृष्णरूपेण सम्पद्यमानं करोति इत्यर्थः। कृष्णीकरोति। एवम् अत्र इदं रूपम् अस्माभिः साधितम्। एतावान् विषयश्च प्रवृत्तः अस्मिन् 15 पाठे। अधुना तावत् तद्धितेषु स्वार्थिकप्रकरणस्य अस्य अस्माकं क्रमे तत्र 16 पाठः भवति आरब्धः। अस्मिन् 16 पाठे तत्र अग्रे अस्माभिः पठनीयं वर्तते। किं कथयति व्याख्याता कृष्णीकरोति इति प्रयोगविषये, तत् पश्यामः। अत्र वस्तुतः अकृष्णः नटः प्रकृतिभूतः एवं किल। यः नटः सः अकृष्णः अस्ति आदौ तु, स तावत् कृष्णभावं विकारं प्राप्नुवन् एवं खलु, नाम कृष्णत्वं प्राप्नोति खलु, सः प्राप्नुवन् सम्पद्यमानत्वात्, नाम सम्पद्यमानः एषः एव वर्तते यः एतावता विकारं न प्राप्तवान् वर्तते, प्राप्नुवन् वर्तते। विकारः नाम तदेव कृष्णत्वेन तस्य परिवर्तनं। सम्पद्यमानत्वात् सम्पद्यकर्ता भवति, नाम सम्पद्यक्रियायाः कर्ता एषः भवति, अथवा सम्पद्यमानक्रियायाः कर्ता एषः भवति इति। तत्र अभेदारोपम् अवलम्ब्य वर्तमानः विकारभूतकृष्णवाचकः शब्दः इति।
नाम अभेदारोपम् अवलम्ब्य नाम अभेदो न भवति। वर्तमानः विकारभूतकृष्णवाचकः शब्दः नाम विकारभूतः एषः कृष्णवाचकः शब्दः भवति इति। अत एव विकारात्मतां प्राप्नुवन् प्रकृतौ वर्तमानात् विकारशब्दात् स्वार्थे द्विर्वा भवति इति। नाम यः अविकारावस्थायां वर्तते कृष्णः, यश्च विकारं प्राप्नुवन् वर्तते, तथा कृष्णवर्णरागादिना तत्र अविकृते कृष्णे विकृते च कृष्णे अभेदः एव अस्ति खलु, भेदः नास्ति खलु। अतः नाम अकृष्णावस्थायां यः कृष्णः वर्तते, नाम कृष्णत्वेन विकारं प्राप्नुवन् स एव सम्पद्यकर्ता भवति। नाम विकारं विकारस्थितेः प्राप्तिकर्ता अपि अयमेव कृष्णः भवति इति खलु। अभेदारोपम् आलम्ब्य वर्तमानः नाम यद्यपि एतावता सः न सम्पन्नः वर्तते, तत् सम्पद्यमानः वर्तते अथवा सम्पत्स्यते, तथापि सम्पद्यकर्ता स एव भवति। कुतः? तत्र अभेदेन आरोपः न, अभेदेन तत्र कर्तृत्वस्य आरोपणं स्थापनं क्रियते। स एव सम्पद्यमानस्यापि कर्ता भविष्यति, अन्यः तु न भविष्यति। आं द्रष्टुं सः वर्णान्तरेण किञ्चित् विचित्रः अथवा पृथक् भासते, परन्तु सः पृथक् नास्ति, स एव तत्र सम्पद्यमानस्य कर्ता वर्तते इति आशयः। एवं किल? कथयति तस्मात् च्विप्रत्ययः चकारः इत् इकारः उच्चारणार्थः। एवं किल? नैव, च्विप्रत्ययः चकारः इति इकारः सत्यं, सम्यक् सम्यक्, च्वि इति प्रत्यये तस्मिन् परे अकारस्य ईत्वं तदनन्तरं वेरप्रयुक्तस्य इति वकारलोपः। कृष्णीति ईकारान्तम् अव्ययम्। एवं खलु, अव्ययमपि अस्ति, गतिसंज्ञको क्षन्तव्यं निपातसंज्ञकोऽपि अस्ति, भवन्तः स्मरेयुः। निपात एका जना, नैव प्राग्रीश्वरान् निपाताः। ततः पूर्वमेव खलु ऊर्याच्युडाचश्च इति पठितम् अष्टाध्याय्याम्। अतः च्विप्रत्ययान्तानां निपातत्वं भवति, च्विप्रत्ययान्तानां गतिसंज्ञा अपि भवति। यतः तस्मिन् गतिसंज्ञायाः अधिकारे च्विप्रत्ययोऽपि वर्तते, च्विप्रत्ययान्तम् अपि वर्तते। अतः अत्र कदाचित् इत्थं न शङ्कनीयं, किं यत् कृष्णीकरोति इत्यत्र समासः कथं, पृथक् पृथक् किम् एतत् पदद्वयं नास्ति वा? कृष्णी इति पृथक् अव्ययत्वेन पदं, करोति इति क्रियापदं पृथक्, तर्हि असंहितया लेखनीयं खलु। कृष्णी इति पृथक् लेखनीयं, करोति इति पृथक् लेखनीयं, परन्तु संहितया समस्तपदमिव इदं दृश्यते। समस्तपदं चेत् करोति इति क्रियापदेन सह कृष्णी इत्यस्य तत्र समासः कुतः? इति चेत् समासः अस्ति, समासः नास्ति इति वयं न कथयामः, परन्तु शास्त्रीयः समासः नास्ति। अत्र अव्ययीभावः वर्तते, द्वन्द्वः वर्तते, बहुव्रीहिः वर्तते, तत्पुरुषो वा वर्तते इति वक्तुं न शक्नुमः। संहितया तत्र समसनं नाम सामीप्यम् एकपदत्वं दृश्यते, परन्तु नियमः कः? संहितायामपि नियमः कः इति चेत् ते प्राग्धातोः इत्युच्यते खलु। ते के? गत्युपसर्गसंज्ञाः। यथा
गच्छति आगच्छति तत्र आङ् गच्छति इत्यनेन सह कश्चन शास्त्रीयः समासः अस्ति इति न खलु कथयामः। यतो हि तिङन्तेन समासस्तु न भवति, स तु वेदे एव भवति। अनुव्यचलत् पर्यभूषयत् इत्यादिषु पठितं खलु समासे। अतः अयं यथा प्रादिनाम् अस्माभिः क्रियापदात् पूर्वम् अनुप्रयोगः अथवा प्रयोगः क्रियते, तद्वत् च्विप्रत्ययान्तानामपि प्रयोगः भवति गतिसंज्ञकत्वात्। ते प्राग् धातोः नाम गत्युपसर्गसंज्ञाः धातोः प्राग् उपयुज्यन्ते। अतः कृष्णी इति पूर्वकत्वात् कृधातोः लटि कृष्णी करोति इति रूपं सिद्धं भवति। शास्त्रीयः कः समासः अत्र इति तु न शङ्कनीयम्। समीचीनम् इति कश्चन विषयः अत्र उक्तः। उदाहरणान्तरं पश्यामः। मूले पश्यन्तु, ब्रह्मी भवति इति उदाहरणमुक्तम्। कथयति अब्रह्म ब्रह्म सम्पद्यमानं भवति इत्यर्थः। कृधातोः अनुप्रयोगे उदाहरणं दत्तम्, अधुना भूधातोः अनुप्रयोगे उदाहरणं दीयमानम् अस्ति, अथवा भूधातोः योगे उदाहरणम् अत्र उच्यमानं वर्तते। एवं किल। कथयति ब्रह्मन् शब्दात् च्विः। एवं किल। अब्रह्म ब्रह्म सम्पद्यमानं ब्रह्मन् इति प्रथमान्तात् च्विः। सुपोधातु प्रातिपदिकयोः इत्यनेन तस्य सुपः लुक् भवति सु इत्यस्य। कथयति अन्तर्वर्तिनीं विभक्तिमाश्रित्य पदत्वान् न लोपः। नाम यः सु अत्र लुप्तः, यस्य सुपोधातु प्रातिपदिकयोः इत्यनेन लोपः जातः, तस्य आश्रयणं कृत्वा नाम प्रत्ययलक्षणत्वेन न लोपः प्रातिपदिकान्तस्य इत्यनेन अस्य नकारस्य लोपः भवति। एवं खलु ब्रह्मच्वी। कथयति ईत्वम् इति भावः। एवं किल। न लोपः सुपसर्गसंज्ञातो विधिषु इत्यनेन न लोपः अत्र च सिद्धः एव अस्ति। अतः ब्रह्मी ईत्वं केन अस्य चो इत्यनेन ब्रह्मी भवति। कथयति अत्यन्तस्वार्थिकानाम् एव प्रातिपदिकात् उत्पत्तिः, न तु सुबन्तादिति नियमः। अतो न च्वेः प्रातिपदिकात् उत्पत्तिः। नाम अत्यन्तस्वार्थिकाः सन्ति ये प्रत्ययाः, ते तु साक्षात् प्रातिपदिकात् उत्पद्यन्ते इति अस्माभिः पूर्वं पठितम्। च्विप्रत्ययस्तु तथा नास्ति। अयं तु अत्यन्तस्वार्थिकः नास्ति। अत्र तु अभूततद्भावसदृशः कश्चन अर्थो वर्तते। एवं खलु। कथयति अतएव अगौर्गौः सम्पद्यते गो अभवत् इत्यत्र च्यन्तस्य गोशब्दस्य एङ्गः पदान्तादति इति पररूपम् उदाहृतं भाष्ये सङ्गच्छते इत्यर्थम्। एवं खलु। गो भवति इत्यस्ति, पदान्तात् एङः। यदि अत्र प्रत्ययलक्षणत्वं समाश्रित्य अथवा तदेव अन्तर्वर्तिनीं विभक्तिं समाश्रित्य सुबन्तत्वं गोशब्दस्य न स्वीक्रियेत तर्हि पदान्तत्वं न लभ्येत। पदान्तत्वं यदि न लभ्येत तर्हि अभवत् इति इत्यस्य अकारे परतः एङः पदान्तादति इत्यनेन पररूपं न स्यात्। वनव च्यन्तस्य गोशब्दः, च्यन्तः गोशब्दः अत्र वर्तते, स च सुबन्तादेव विधीयते। अतः एव तस्य प्रत्ययलक्षणत्वम् आश्रित्य सुबन्तत्वं तत्र लभ्यते। एवं किल। एङः पदान्तादिति पररूपम् उदाहृतं भाष्ये सङ्गच्छते इत्यलं। नाम भाष्ये अतएव तस्य सङ्गतिः भवति। अन्यथा यदि च्विप्रत्ययः सुबन्तान्न स्यात् तर्हि केवलात् प्रातिपदिकादेव स्यात्, तर्हि गो भवतीति अगौर्गौः सम्पद्यते इत्यर्थे गो भवति इत्यत्र पूर्वरूपमेव न स्यात्। एङः अर्थात् गो इत्यत्र विद्यमानः ओ रूपः यः एङ्
तस्य पदान्तत्वाभावात्। एवं खलु कृतायां तु सुबन्तात् चिप्रत्ययस्य उत्पत्तौ क्लेशः नास्ति, सोऽपि प्रयोगः सङ्गच्छते। ब्रह्मी भवति इत्यादयः प्रयोगाः अपि तत्र सम्पद्यन्ते, सङ्गच्छन्ते। एवं किल। ततः ब्रह्मी भवति इति उदाहृतं। गङ्गी स्यात् इत्यपि अस्ति तत्र उदाहरणं मूले। अविशेषात् व्याख्यात्रा तु तत्यक्तम्। एवं किल। तर्हि तत्र अगङ्गा गङ्गा सम्पद्यते। एवं किल। अगङ्गा गङ्गा सम्पद्यते, गङ्गी स्यात्। नैव उक्तं, व्याख्यात्र उक्तमस्ति, अहमेव अग्रे दृष्टवान् भ्रमवशात्। अगङ्गा गङ्गात्वेन सम्पद्यमाना स्यात् इत्यर्थः। अस्य चौ इति ईत्वं, तदेव गङ्गा इत्यत्र विद्यमानः यः आकारः वर्तते तस्यापि ईत्वम्। अकारस्य ह्रस्वस्य एव ईत्वम् इति तु नास्ति। कुतः? यतोहि तत्र यस्तावान् आकारः नैव, अस्य चौ इत्यत्र यः अकारः सः तत्र तपरस्सन् न पठितः वर्तते, अतः सः दीर्घप्लुतानामपि ग्रहणं कर्तुं शक्नोति। न च सः विधीयमानः, विधीयमानस्तु ईत् तत्र वर्तते। सम्यक्। अग्रे उदाहरति। दोषाभूतम् अहः इत्यस्ति। सम्यक्। परन्तु तदर्थं तत्र किञ्चन वार्तिकं किल पठितं वर्तते पूर्वं मूले। अव्ययस्य च्वौ ईत्वं नेति वाच्यम् इत्यस्ति। वार्तिकस्य अर्थः स्फुटः वर्तते। नाम अव्ययात् कस्माच्चित् परतः यदि च्वि प्रत्ययः वर्तते तर्हि तस्य ईत्वं न भवति इति वक्तव्यम् इति भावः। अतः तदेव दोषाभूतमहः दिवाभूतं रात्रिः इति उदाहरणद्वयं तत्र सम्भवति। एवं किल। कथयति दोषेत्याकारान्तम् अव्ययं रात्रौ इत्यर्थे वर्तते। आकारान्तमिदम् अव्ययं रात्रेः अर्थे वर्तते, दोषा इति। एवं किल। इह तु रात्रिः इत्यर्थे वर्तते। एवं खलु। कथयति अदोषाभूतम् अहः बहुलमेघावर्णान्धकारात् दोषाभूतम् इत्यर्थः। अदोषाभूतम् अहः, अहः अर्थात् दिवसः, दिनं, दिवाकालः। एवं खलु। तस्य कृते वयम् अधुना रात्रिः वर्तते अथवा रात्रिकालः एषः इति वक्तुं शक्नुमः वा? न खलु। परन्तु तादृशं लक्षणं, प्रकृतेः तत्र तादृशी स्थितिः यदि उत्पद्येत, ओः रात्रिः अस्ति इति इव भाति इति यदि भासमानं वर्तते, तदा अयं प्रयोगः सम्पद्यते। दोषाभूतम् अहः नाम तदेव आकारान्तम् अव्ययम् इदं भवति इत्युक्तमेव। बहुलमेघावर्णान्धकारात् दोषाभूतं। तत्र
श्रावणादौ अथवा वृष्टिकाले बहवः मेघाः उपस्थिताः किल भवन्ति आकाशे यदा, तदा तत्र कदाचित् कृष्णमेघाः भवन्ति। दिवा एव इत्थं भाति, ओह् इदानीं तु रात्रिरिव जायमाना वर्तते। अथवा यदा सूर्यग्रहणं भवति तदापि क्वचित् तु सम्यक्तया दिवाकाले एव अन्धकारः जातः भवति, एवं खलु। दिवाभूता एवम् अस्तु। तर्हि प्रकृते दोषात् च्वि सर्वलोपः च्वेः ईत्वं तु न भवति। अव्ययस्य च्वौ ईत्वम् इति वाच्यं, यतोहि दोषः इति अव्ययं भवति। अग्रे कथयति दिवाभूता रात्रिः इति कथयति। दिवेत्याकारान्तम् अव्ययम् अहनि इत्यर्थे, एवं खलु। कथयति अह इह तु अहः इत्यर्थे वर्तते। नाम अत्र रात्रिः नाम तत्र दिवा इति अकारान्तम् अहनि इति नाम सप्तम्यन्तर्थे नाम अधिकरणार्थः तत्र भवति, परन्तु प्रकृते तथा नास्ति। प्रकृते तु अहः नाम दिनम् इत्यस्मिन् अर्थे वर्तते, अत्र अधिकरणार्थः नास्ति। गत उदाहरणे अपि एवमेव, एवं खलु। नाम रात्रौ इत्यर्थे वर्तते इत्युक्तं खलु किं दोषः इति, परन्तु प्रकृते तु रात्रिः इत्यस्मिन् अर्थे स्वीक्रियते। नाम अधिकरणप्रधानत्वम् अथवा अधिकरणार्थः तत्र नास्ति इति। समीचीनं। कथयति चन्द्रिकातिशयवशात् अहर्भूता इत्यर्थः, एवं किल। पूर्णिमा भवति खलु, तदा चन्द्रस्य प्रकाशः तावान् भवति, वयं बहिः उपविश्य यत्किमपि कार्यं कर्तुं शक्नुमः विना कृत्रिमप्रकाशं करदीपादिकम् अगृहीत्वा एव रात्रौ क्वापि विचरणं कर्तुं शक्नुमः। तथा तावान् प्रकाशः भवति। तर्हि तादृशी सा रात्रिः दिवाभूता रात्रिः भवति, एवं खलु। तर्हि दिवा इत्यपि अव्ययं वर्तते। अस्यापि अव्ययस्य चौ ईत्वं नेति वाच्यमिति वार्तिकेन ईत्वस्य निषेधः उच्यते। दिवाभूता इति प्रयोगः सिद्धः भवति। एवमेव लिङ्गान्तरेषु अपि यत्र प्रयोगः सम्भवति दिवाभूतं दिवाभूतः इत्यादिकं, यदि तत्र प्रसङ्गानुसारं तादृशी विवक्षा भवति तर्हि समीचीनं। ततः तत्र अग्रे उच्यते व्याख्यात्र ननु अव्ययस्य चौ ईत्वं न, अव्ययस्य चौ ईत्वन्नेति वाच्यमिति वार्तिकम् उक्तं खलु। इति वार्तिकम् अस्य चौ इति सूत्रभाष्ये न दृश्यते इत्यतः एतच्चेति मूले पश्यन्तु। एतच्च अव्ययीभावश्च इति सूत्रे भाष्ये उक्तम्। एतत् नाम किम्? अव्ययस्य चौ ईत्वं नेति इति अस्य चौ इत्यत्र भाष्ये भविष्यति इदं वचनम् इति अन्वेषणं कर्तुं यदि गच्छामः, न, तत्र नास्ति। यदि तत् सूत्रसम्बद्धमिदं वार्तिकं, परन्तु तत्र नास्ति। अतः कदाचित् एवमपि भवति। अस्तु, इदं वार्तिकं तत्र पठितमस्ति इति पश्यामः, एकवारं न वा पठितं वर्तते, तर्हि तत्र वयं तु न प्राप्नुमः। परन्तु ग्रन्थकृद्भिः तु शास्त्रं पठितं वर्तते समग्रं, ते जानन्ति किं वचनं क्व अस्ति। अतः ते अस्माकं सौकर्यार्थं तथा सूचयन्ति। नाम एतद्वचनं भवन्तः अस्य चौ इत्यत्र न प्राप्स्यन्ति, इदं वचनं तु अव्ययीभावश्च इति सूत्रे भाष्ये उक्तं वर्तते इति। समीचीनम्। अग्रे कथयति
गार्गी भवति इति वक्ष्यन्नाह इति। गार्गी भवति इति तत्र उदाहरणं साधनीयं वर्तते। अतः तस्य उदाहरणस्य साधनाय तत्र सूत्रस्य अपेक्षा वर्तते, यस्य तत्सूत्रम् आह कथयति। क्यच्योश्च इत्यस्ति। तत्र क्यश्च च्विश्च क्यच्वी तयोः क्यच्व्योः सप्तमी विभक्तेः द्विवचनान्तम् इदं पदं भवति। इतरेतरयोगद्वन्द्वसमासश्च अस्मिन् पदे भवति। च इति अव्ययितं तु अस्ति एव। पश्यन्तु, षष्ठं सूत्रमिदं। तत्रापि चतुर्थः पादः 25-शततमं च इदं सूत्रं भवति। समीचीनम्। ततः अग्रे कथयति। अल्लोपो नः इत्यस्मात् लोपः इति हलस्तद्धिते, नाम अत्र सूत्रार्थः कथं ज्ञातव्यः तत् सर्वम् अनुवृत्तिं दर्शयति व्याख्यातः। अल्लोपो नः इत्यस्मात् लोपः इति हलस्तद्धितस्य इत्यस्मात् हलः इति सूर्यतिष्यागस्त्यमत्स्यानाङ्ग्य उपधायाः इत्यतः य इति आपत्यस्य च तद्धितेनाति इत्यस्मात् आपत्यस्य इति च अनुवर्तते। सर्वाणि इमानि सूत्राणि अस्माभिः पठितानि वर्तन्ते। तदाह हलः परस्य इति सूत्रार्थः अवलोक्यताम्। मूले हलः परस्य आपत्ययकारस्य लोपः स्यात्। क्येच्वौ च परतः क्यप्रत्ययः यदा परतः भवति तदा च्विप्रत्ययश्च यदा परतः भवति तदा। समीचीनम्। गार्गी भवति इति साधनीयमस्ति। कथयति। अगार्ग्यो गार्ग्यः सम्पद्यमानः भवति इति अर्थः। नाम विग्रहोऽपि एवं भवति। कथयति। ञयन्ताच्चौ अर्थात् गार्ग्य इति गर्गादिभ्यो ञञ् इति आपत्यार्थे ञञ् इति विधीयते किल। सः ञञ् अस्ति अत्र स च अस्मिन्नेव प्रकरणे, नाम तद्धितप्रकरणे एव अस्माभिः पठितम् आपत्याधिकारे। कथयति। ञयन्ताच्चौ यकारस्य लोपः। ञयन्ताच्चु प्रत्ययः यदा परतः भवति तदा यकारस्य तत्र लोपो भवति। एवं खलु। वेर्लोपः इति अग्रे कथयति। सर्वलोपः भवति। का स्थितिः जायते। गार्ग्य ञयन्ताच्चौ प्रति यकारस्य लोपः उक्तः खलु केन। क्यच्योश्च इत्यनेन। तर्हि गार्ग् एवं किल। तत्र गार्ग् च्वि भवति इति स्थितिः भवति। अग्रे कथयति। वेर्लोपः मकारस्य लोपः भवति। अग्रे कथयति। यकारस्य तु परन्तु किच्योश्च इत्यतः पूर्वमत्र ईत्वमपि खलु विधेयं। गार्ग्य इत्यत्र अन्ते ईकारोऽपि वर्तते किल। वा न वा। अस्य चौ इत्यनेन तत्तु भवत्येव। अतः गार्ग् य ई भवति इति स्थितिः अस्ति। तदनन्तरम् इदं कार्यं कर्तव्यं किं। क्यच्योश्च यकारस्य लोपः जातः। का स्थितिः जाता। गार्ग् ई भवति। कथयति। नाम च्वि अपि तत्र वर्तते। वेर्लोपः नाम तस्य च्वि इत्यस्य यः वकारः अपृक्तभूतः तस्य लोपः भवति। गार्ग् ई। अग्रे कथयति। यकारस्य तु
आपत्यस्य च तद्धितेनाति इति यलोपो न सम्भवति। एवं खलु तेनैव लोपः भवतु इति किमर्थमिदं सूत्रम् इति न सम्भवति। कुतः ईकारेण व्यवधानात् अस्य चो इत्यनेन मध्ये ईकारः ईत्वं कृतं वर्तते खलु, तेन व्यवधानं भवति। अतः तेन अत्र लोपः वक्तुं न शक्यः। अग्रे कथयति हलस्तद्धितस्य इत्यपि न सम्भवति। एवं किल हलस्तद्धितस्य इत्यनेन सूत्रेणापि न सम्भवति। कुतः तस्य इति अर्थवत्वेन विधानात्। अतो वचनम् इति भावः। हलस्तद्धितस्य व्याख्याता कथयति तस्य इति अर्थवत्वेन विधानात्। तस्य इति वक्तव्यं वा तद्धितस्य इति वक्तव्यं वा? एवं खलु तत्र तदेव इदं सूत्रमस्माभिः पठितं, परन्तु अर्थवत्वेन नाम अभिप्रायः न ज्ञातः। हलः उत्तरस्य तद्धितयकारस्य उपधाभूतस्य। एवं खलु लोपः स्यात् इति परे इति। तर्हि अत्र प्रवृत्तिरस्ति वा? ईत्वं कृतमस्ति अस्माभिः। अस्तु, तर्हि हलः उत्तरस्य तद्धितयकारस्य गार् ग य इति रेफयः हल्, रेफः यः हल्, तस्मात् रेफात् परतः तद्धितयकारः वर्तते ञयः य उपधाभूतस्य, उपधाभूतः एव सः अस्ति। एवं खलु अलोन्त्यात् पूर्वोपधः अ इत्यस्य स्थाने इ यः विहितः अस्माभिः अस्य चौ, तस्य उपधाभूतः एषः वर्तते खलु। लोपः स्यात् इति परे, तस्य लोपः भवति कदा? यदा इ इति परतः भवति। अत्र इ परतः वस्तुतः नास्ति, यकारात् परतः अस्ति, परन्तु एषः यकारः उपधात्वं सम्पादयेत्। तादृशवर्णात् परतः तु इ नास्ति खलु। वा न वा? स्त्रियां यथा भवति गार्ग्या तदनन्तरं ङी भवति, तत्र यः अकारः वर्तते अन्ते, एवं खलु, ततः परः इ अपेक्षितः वर्तते। एवं खलु अकारः तु तस्य उपधात्वसम्पादनाय भवति, कस्य? यकारस्य। प्रकृते च अकारस्य ईत्वं विहितम्, अतः उपधात्वं वर्तते यकारस्य। अतः तस्य हलस्तद्धितस्य इत्यनेन लोपः वस्तुतः भवितुं नार्हति। कुतः? यतोहि गार्ग य इ इत्यवस्थायाम् अस्मात् इ इत्यतः अग्रे इ नास्ति, यकारात् परतः अस्ति, तदङ्गीकुर्मः। यः अस्य चौ इत्यनेन लब्धः वर्तते तदङ्गीकुर्मः, परन्तु इ इत्यस्मात् अग्रे ईकारः नास्ति, इति ईत् परतः नास्ति। वा न वा? यदि च अयम् ईकारः एव निमित्तत्वेन गृह्येत, यः अस्य चौ इत्यनेन लब्धः वर्तते, तर्हि तु यकारः उपधायां न लभ्यते, अतः आहत्य हलस्तद्धितस्य इति न प्रवर्तते। अतः इदं सूत्रम् अत्र यकारलोपार्थम् अपेक्षितम्। परन्तु व्याख्यात्रा यदुक्तं, किमुक्तं पश्यन्तु। तस्य नाम हलस्तद्धितस्य इति अर्थवत्वेन विधानात्। ततोऽधिनिकारः किं कथयति पश्यामः। इह ययन्तात् सुपि ततः चिप् प्रत्यये कृते आपत्यस्य च तद्धितेनातिथि यलोपो न भवति, इकारेण व्यवधानात् इति बोध्यम्। अस्तु, हलस्तद्धितस्य इत्यस्य विषये
तत्त्वबोधिन्यां चर्चा नास्ति, परन्तु एषः यत् कथयति अस्माकं बालमनोरमाकारः, नाम हलस्तद्धितस्य इत्यपि न भवति, तस्य इति अर्थवती एव विधानात्। वस्तुतः तत्र ईतिति वक्तव्यं वा इति मम भाति। अतः अत्र पाठभेदः द्रष्टव्यः इति अहं चिन्तयामि। मम यदि भवतां पुस्तके ईति इति अस्ति तर्हि तु क्लेशो नास्ति। एवं खलु, परन्तु इति यदि अस्ति तर्हि तु क्लेशः अस्ति, वा न वा? अन्यथा व्याख्यातुः अस्याः पङ्क्तेः तत्र समन्वयनं न भवेत्। अस्तु तर्हि ईति इति अस्ति इति कृत्वा पङ्क्तेः समन्वयनं कुर्मः। किं तस्य ईति अर्थवत्वेन विधानात्, नाम अर्थवान् ई यदा परतः भवति तदा एव तस्य विधानं भवति, वा न वा? परन्तु प्रकृते यः अस्य चो इत्यनेन लब्धः ईकारः अङ्गीकुर्मः, सः अनर्थकः। सार्थकः अस्ति चेदपि हलस्तद्धितस्य इत्यस्य कृते सः निमित्तभूतः न भवति खलु। यतः स एव निमित्तभूतः यदि स्वीक्रियेत तर्हि यकारः उपधात्वेन न लभ्येत, वा न वा? यतः तस्मात् परतः यदि इ अस्ति तदा एव लोन्त्यात् पूर्वभूतः इत्यस्य पुरतौ सत्यां यकारः उपधाभूतः लभ्येत इति मम भाति। अन्यं विशेषं तु भवन्तः अपि अत्र पश्येयुः एव। समीचीनम्। अथवा उद्ग्रन्थः अत्र कदाचित् द्रष्टव्यः, अथवा पाठभेदः अपि द्रष्टव्यः। समीचीनम्। अस्तु, अग्रे कथयति। अतो वचनमिति भावः, नाम सूत्रद्वयेनापि यकारलोपः न प्राप्नोति, अतः क्यच्योश्च इति वचनं क्रियते इति भावः। एवं किल? तत्र क्यच्योश्च इत्यस्य क्यची रूपं तु कदाचित् नामधातुप्रकरणे अग्रे अस्माभिः द्रक्ष्यते। तत्र गार्गीयते, गार्गीयति, वात्सीयति इत्यादीनि उदाहरणानि काशिकायां दृश्यन्ते। प्रकृतग्रन्थे तत्र नामधातुप्रकरणे सुपात्मनः क्यच् इत्यादि सन्दर्भे यत्र क्यचः चर्चा भविष्यति तत्र तानि उदाहरणानि प्रदास्यन्ते इति अहं चिन्तयामि। सद्यः अत्र च्विसम्बद्धमेव उदाहरणं दत्तं तावदेव। अस्तु, अग्रे कथयति। व्याख्याता अग्रिमसूत्रं प्रति प्रवेशयन्नस्ति। कथयति, अथ शुचि भवति इति वक्ष्यन्नाः, नाम शुचि भवति इत्यादयः प्रयोगाः वक्ष्यन्ते, ते कथं सिद्ध्यन्ति? अतः तदर्थं तत्र नाम दीर्घविधानार्थं किञ्चन सूत्रमपेक्षितम्। अग्रे तदपि अशुचिः शुचिः भवति इत्यस्मिन् अर्थे शुची भवति। एतावता अस्माभिः अकारस्य एव ईत्वं दृष्टम्, अव्ययेषु तस्य निषेधः दृष्टः, परन्तु शुचि इत्यत्र तु ईकारान्तत्वं वर्तते। इकारस्य तत्र ह्रस्वः च ईकारः वर्तते, तस्य अस्य चो इत्यनेन तु ईत्वं भवितुं नार्हति, यतः तेन तु अकारस्य एव ईत्वम् उच्यते। तर्हि अत्र इकारस्य ईरूपेण कथं प्राप्तिः स्यात्?
तदर्थम् अग्रिमं सूत्रमत्र आरभ्यमाणं वर्तते। सूत्रं वर्तते एवं च्वौ च इति। तत्र च्वौ इति सप्तम्यन्तं भवति, च इति च अव्ययपदं भवति। एवं किल। आहत्य द्वे पदे अस्मिन् सूत्रे भवतः अङ्गाधिकारे इदमपि सूत्रम् अङ्गस्य इति अनुवर्तते। ततश्च प्रकृते अकृतसार्वधातुकयोर्दीर्घः इत्यस्मात् दीर्घः इति अनुवर्तते इति कथयति व्याख्याता। दीर्घस्यादिति अकृतसार्वधातुकयोः इत्यतः तदनुवृत्तेरिति भावः। एवं किल। अतः सूत्रार्थः द्रष्टव्यः। मूले अवलोक्यतां च्वौ परे पूर्वस्य दीर्घः स्यात्। चिप् प्रत्ययः परतः यदि वर्तते तर्हि ततः प्राक्तनं यत्किमपि अस्ति तस्य दीर्घः भवति। नाम स्वरः एव भविष्यति, यतोहि तत्र स्वरस्य एव धर्मः ह्रस्वः दीर्घः प्लुतो वा। अतः ह्रस्वस्वरः यदि कश्चन तर्हि तस्य दीर्घस्वरत्वेन एतेन परिवर्तनं करिष्यति इति भावः। अग्रे कथयति तर्हि तत्र मूले पश्यन्तु। शुचिः भवति पटुः स्यात्। तर्हि अशुचिः शुचिः भवति। अशुचिः शुचिः भवति, सत्यं शुचिः भवति, अथवा अशुचिः शुचिः सम्पद्यते, शुचिः भवति। अत्र शुचि नाम च्वि इत्यस्य तद् च्वि परतः प्रकृते च्वौ च इत्यनेन शुचि इत्यत्र विद्यमानः यः इकारः तस्य दीर्घः भवति, शुचिः भवति इति तत्र प्रयुज्यते। एवं किल। ततः प्रकृते अन्यत् रूपं पटुः स्यात् इत्यपि खलु रूपं दत्तम् अस्ति। अपटुः पटुः भवति। अतः अत्रापि पटुशब्दात् अस् धातोः अनुप्रयोगे पटु इत्यत्र यः वर्तते उकारः तस्य चौ च इत्यनेन दीर्घो भवति। पटुः स्यात् इति रूपं तत्र भवति। अग्रे व्याख्याता कथयति अव्ययस्य इति मूले पश्यन्तु। अव्ययस्य दीर्घत्वं न इति केचित्। नाम प्रकृतेपि इत्थं कथयन्ति केचन। पूर्वं तु पठितमेव अस्माभिः। अव्ययस्य चौ इति ईत्वन्नेति वाच्यं, परन्तु तत् ईत्वविषये उक्तं, परन्तु दीर्घविषयेपि केचन कथयन्ति। नाम अव्ययं यदि वर्तते तस्य दीर्घत्वं न इति केचित् इति केचन कथयन्ति। कथयति अकृतसार्वधातुकयोः इत्यतः तदनुवृत्तेरिति भावः। नैव अग्रे अग्रे व्याख्यानम् अव्ययस्य इति तत्र पश्यन्तु। अव्ययस्य चौ च इति दीर्घः न इत्यर्थः। मूले उक्तं खलु अव्ययस्य दीर्घत्वं न इति केचन कथयन्ति। कथयति तेन स्वस्ति स्यात् इत्यत्र चौ न दीर्घः इति भावः। न स्वस्ति स्यात् इति कश्चन प्रयोगः वर्तते, तत्र च्यर्थः विवक्षितः, अतः दीर्घो न भवति। एवं किल इति केचन कथयन्ति, परन्तु तत्र उच्यते तन्निर्मूलं। तत्तु नाम प्रामाणिकं वचनं नास्ति। तत् व्याख्याता कथयति तन्निर्मूलमिति। भाष्यादौ अदृष्टत्वात् इति भावः। भाष्यादिषु ग्रन्थेषु आदिशब्देन अन्येपि ग्रन्थाः तत्र द्रष्टव्याः। वार्तिकं वा अथवा सूत्रं वा अथवा
उत्तरवर्तीनां शिष्टानां प्रामाणिकव्याकरणग्रन्थाः। कथयति तर्हि स्वस्ति स्यात् इति न स्यात् दीर्घप्रसङ्गात् इत्यतः। नाम तर्हि स्वस्ति स्यात् इति कश्चन प्रयोगः वा न वा। स्वस्ती स्यात् इत्येव वक्तव्यं भवेत्, पटू स्यात्, शुची स्यात् इत्यादिवत्। इत्यतः स्वस्ति स्यात् इति द्वितीयमूले पश्यन्तु। स्वस्ति स्यात् इति तु महाविभाषया च्वेः अभावादिदं सिद्धम्। मानव महाविभाषा समर्थानां प्रथमाद्वा तस्याः सर्वत्र सम्बन्धः अस्ति एव खलु तद्धितेषु। तत्र तत्र विशेषवचनसामर्थ्याद् वा विधानसामर्थ्याद् वा सा वार्यते, परन्तु अस्ति तु सा सर्वत्र समग्रेऽपि तद्धितप्रकरणे अस्त्येव। एवं किल। अतः स्वस्ति स्यात् इति पक्षे वाक्यमपि भवितुमर्हति, क्लेशो नास्ति। च्विप्रत्ययान्ततया च्विप्रत्ययः तत्र नित्यतयैव प्रवर्तते इति नास्ति, पक्षे वाक्यमपि युज्यतां स्वस्ति स्यात् खलु। अतः स्वस्ति स्यात् इत्यत्र दीर्घ एव न भवति, अव्ययस्य दीर्घ एव न भवति, स्वस्ति इति अव्ययं वर्तते इति तु न वक्तव्यं। कुतः तादृशः सिद्धान्तः नोक्तः। अतः महाविभाषया च्वेः अभावात्, नाम यस्मिन् पक्षे च्युर् न भवति महाविभाषाबलात्, तत्र व्याख्याता किञ्चित् कथयन् अस्ति, पश्यामः। ननु महाविभाषया दीर्घाभावे स्वस्ति स्यात् इति सिद्धावपि कदाचित् स्वस्ती स्यात् इति दीर्घो दुर्वारः इति शङ्कते। नाम अस्तु, च्विप्रत्ययः यत्र न विवक्षितः तत्र स्वस्ति स्यात् इति भवति, परन्तु महाविभाषा विकल्पः खलु। तर्हि एकस्मिन् पक्षे स्वस्ति स्यात् इति, अपरस्मिन् पक्षे च्विप्रत्ययः विधीयताम् इत्येव खलु महाविभाषायाः अर्थः। महाविभाषाकारणात् सर्वथा निषेधः क्रियते इति तु नास्ति खलु। अतः पक्षे च्विप्रत्ययान्ततया स्वस्ति स्यात् इत्यपि स्यात् इति शङ्कते। किं शङ्कते? स्वस्ति इत्यादित्यपि पक्षे स्यात् इति मूले पश्यन्तु। स्वस्ति स्यात् इत्यपि पक्षे स्यात् इति चेत् अस्तु वा न वा। कथयति इष्टापत्तिरित्यतः अस्त्विति दीर्घ तदभावाभ्यां तद् रूपद्वयमिति शेषः। एवं खलु। नाम यदि स्वस्ति स्यात् इत्यपि स्यात्, नाम इत्यपि प्रयोगः क्वापि स्यात्, तर्हि अस्तु, तर्हि दीर्घः अस्तु। कथयति अग्रे व्याख्याता प्रामाणिकत्वात् उभयमपि आदर्तव्यमिति भावः। नाम यदि शिष्टेन तथा प्रयोगः क्वापि कृतः तर्हि वक्तुं शक्यते, नाम सोऽपि प्रयोगः कर्तुं शक्यते, परन्तु अव्ययस्य दीर्घत्वं न इति यदुच्यते तत्तु न, तन्न प्रयुज्यते, तन्न युज्यते। कथयति अग्रे व्याख्याता ननु शिष्टानङ्गीकारात् कथं दीर्घपाठादरः इत्यतः यदि नेष्यते इति मूले पश्यन्तु। यदि नेष्यते तर्हि अनविधानात् च्युरेव नोपपद्यते इत्यस्तु। एवं खलु। नाम शिष्टैः न प्रयुक्तः अयं प्रयोगः, न दृश्यते क्वापि वाङ्मये। एवं किल। तर्हि तु अनभिधानात्, नाम विधानमेव अस्य नास्ति यदि च्युरेव नोपपद्यते तर्हि च्युप्रत्ययस्य उत्पत्तिरेव न भवति इत्यस्तु। नाम भवतु, नाम स्वस्य उपरि दायित्वं न स्वीकृतवान् ग्रन्थकारः चतुरः। एवमेव अन्यत्र बहुत्र वैयाकरणाः एतादृशं चातुर्यं कुर्वन्ति एव, न तदपेक्षितमपि। यतोहि अनन्तः शब्दराशिः, कति शाखाः लुप्ताः वेदस्य, याः पुरतः न सन्ति एव अस्माकं, याश्च श्रुतिपरम्परयापि न रक्षिताः वर्तन्ते, तावता अस्माभिः लिखितरूपेण यदस्ति तदस्ति।
अतः इदमित्थन्तया नैव एवमेव भवति इदमेव शिष्टम् इति वक्तुं न शक्नुमः। आम्, यत्पुरतः वर्तते, यत्पुरतः उपस्थितः वर्तते सः कीदृशः वर्तते इति तु विवेकः अस्माकं हस्ते अस्ति। अर्थात् शिष्टेन प्रयुक्तः वर्तते वा अथवा यः कोऽपि अज्ञः वर्तते तेन प्रयुक्तः वर्तते वा, तत्र निर्णयं कृत्वा वक्तुं शक्यते आम् अयं प्रामाणिकः शिष्टः वर्तते, अतः अयं प्रयोगः साधुत्वकोटो निवेशनीयः इति। यदि नास्ति तर्हि नास्ति इत्येव अत्र अस्य अभिप्रायः वक्तुम्। एवं किल। अग्रे कथयति व्याख्यातः मातृशब्दात् चिप्रत्यये विशेषणाः। रीङ्कृतः मात्रीकरोति, एवं किल। अमातरं मातरं करोति, मातृकरोति। तर्हि मातृ इति प्रथमान्तात् कुर्भस्तियोग इत्यनेन चिप्रत्ययः भवति। ऋङ्कृतः इत्यनेन तदेव रीङादेशः, मातृ इत्यत्र ऋवर्णः यः वर्तते तस्य स्थाने री इति आदेशो भवति। अतः मातृ मात्री करोति इति च रूपं सिद्धं भवति इति एतावान् विशेषः तत्र प्रकृते भवति शौच इत्यत्र। समीचीनम्। अग्रे सूत्रं वर्तते, तस्य आरम्भं मध्ये कुर्मः। अरुर्मनुश्चक्षुश्चेतोरहोजसाङ्गोपश्च इति। सूत्रे त्रीणि पदानि सन्ति इति चिन्तयामि। प्रथमं पदम् अरुर्मनुश्चक्षुश्चेतोरहोजसाम्, चक्षुश्चेतोरहोरजसाम्, अरुर्मनश्चक्षुश्चेतोरहोरजसाम्। सप्तमी क्षन्तव्य, षष्ठी विभक्तेः बहुवचनान्तमिदं। लोपः इति प्रथमान्तं, च इति अव्ययं। व्याख्याता कथयति पश्यन्तु, विग्रहं दर्शयन्नस्ति। अरुस् मनश्चक्षुश्चेतस् रहस् रजस् इत्येतेषाम् इत्यर्थः। एवं खलु, अरुश्च मनश्च चक्षुश्च चेतश्च रजश्च। अरुर्मनुश्चक्षुश्चेतो रहो रजांसि तेषाम्, अरुर्मनुश्चक्षुश्चेतो रहो रजसाम्। एवम् इतरेतरयोगद्वन्द्वसमासः अत्र भवति इति ज्ञातव्यम्। सकारान्ताः इमे प्रायशः नपुंसकलिङ्गे प्रयुज्यन्ते शब्दाः सर्वेपि एते। अरुस् मनस् चक्षुष तेजस् रजस् चेतस् रहस् रजस्। अरुस् मनस् चक्षुष चेतस् रहस् रजस्, सप्तस् शब्दाः आहत्य अत्र वर्तन्ते। सम्यक्। प्रकृते कृभ्वस्तियोगसम्पद्यकर्तृज्विः इत्यस्मात् सूत्रात् सर्वाणि अपि पदानि अनुवर्तन्ते। ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च किञ्च महाविभाषा तु सर्वत्र अस्ति एव। एते अधिकाराः च अत्र लभ्यन्ते। सम्यक्। व्याख्याता अग्रे कथयति, पूर्वेण एव प्रत्ययसिद्धेः, प्राक्तनं यत् सूत्रं वर्तते तेन एव, केन इदम् अस्ति खलु अस्माकं कृभ्वस्तियोगे सम्पद्यकर्तृज्विः। यतोहि एकपञ्चाशम् इदं सूत्रं वर्तते, कृभ्वस्तियोगे सम्पद्यकर्तृज्विः पञ्चाशं सूत्रं वर्तते। मध्ये तु अस्माभिः अन्यानि यानि सूत्राणि दृष्टानि, तानि तु तत्र च्विप्रत्ययसम्बन्धीनि वर्तन्ते। अस्तु, किमर्थमिदं सूत्रमारब्धमिति इतोपि अस्माभिः विस्तरेण पठिष्यते। अस्य उदाहरणानि सर्वाणि अपि साधयिष्यन्ते। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु
स्वार्थिकप्रकरणस्य अस्माकं क्रमे एषः षोडशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।